वनस्पतयः शान्तिर्विश्वे देवाः शान्ति ब्रह्म शान्तिः सर्वगो शान्तिः शान्तिरेव शान्ति समाधिरेधि। यतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयं नः पशुभ्यः सुशान्तिर्भवतु। श्रीमन्महागणाधिपतये नमः। लक्ष्मीनारायणाभ्यां नमः। उमामहेश्वराभ्यां नमः। वाणीष्टुरेव च योगस्य करणं चैव सर्वं विष्णुमयं जगत्। ॐ विष्णुरविष्णुरविष्णुः। श्रीमद्भगः पुरुषस्य विष्णुनः प्रवर्तमानस्य अद्य श्री।